श्रीपरमात्मने नमः श्रीपरमात्मने अथ द्वितीयो अध्यायः अथ द्वितीयो द्वितीयोऽध्याय सञ्जय उवाच संजयवाच तं तथा कृपयाविष्टम् तं तथा अश्रुपूर्णाकुलेक्षणं अश्रुपूर्णाकुलेक्षणं अश्रुपूर्णाकुलेक्षणम् वाक्यं वाक्यंतमिदं वाक्यं

अकीर्ति करम अर्जुन अकीर्ति करमर्जुन क्लेभ्यम्मास्म गमः पार्थ क्लेभ्यम्मास्म गमः पार्थ नैतत्त्वय्युपपद्यते तत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यम् क्षुद्रम् हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप त्यक्तो परन्तप अर्जुन उवाच अर्जुन वाच कथम् भीष्ममहं सङ्ख्ये कथम् भीष्महं सङ्ख्ये द्रोणं च मधुसूदन द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि उदार्हावरिसूदन उजार्सूदन गुरु न हत्वा हि महानुभावान् गुरु हत्वा हि महानुभावान् श्रेयो भोक्तुम् भैक्षमपीह लोके श्रेयो भोक्तुम् भैक्षमपीह लोके हत्वार्थकामास्तु गुरुनिहैव हैव हत्वार्थकामास्तु गुरूणि हैव रुधिर प्रदिग्धान् भुञ्जीय भोगान् रुधिर प्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यद्वाजयेम यदि वा नो जयेयुः याने वहत्वान् जीजिविष्यामस जी जी याने वहत्वान् जीजिविषामस् जी तेऽवस्थितः प्रमुखे धार्तराष्ट्राः ते अवस्थितः प्रमुखे धार्त राष्ट्राः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्म े पृछा धर्म सूढ़ चेता येयस निश्चित ब्रूहि तन्मे श्रेयस निश्चितम ब्रूह तन्मे शिष्यस्ते हम शादी मावा प्रपन्नम शिष्यस्ते हम शादी मा प्रपन्नम न प्रपश्या ममापनुद्यात् नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छो क्षणमिन्द्रियाणाम् यच्छोकमुच्छो क्षणमिन्द्रियाणाम् अवाप्य भूमाव सपत्नमृद्धम् मृद्धम् अवाप्य भूमाव सपत्नमृद्धम् मृद्धम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्यम् संजयवाच संजयवाच एवमुक्त्वा ऋषी केशम् एवमुक्त्वा ऋषिकेशम् गुडाकेशः परन्तप गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीम् बभूवः उक्त्वा तूष्णीम्बभूवः तमुवाच ऋषी केशः तमुवाच ऋषिकेशः प्रहसन्निव भारतन्निव भारत सेनयोरुभयोर्मध्ये सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः विषीदन्तमिदं वचः श्रीभगवान् उवाच भगवान्वाच अशोचानन्वशोचस्त्वम् शोचानन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसे प्रज्ञावादांश्च भाषसे गतासु न गतासुश्च न गतासुश्च गता नानुशोचन्ति पण्डिताः नानुशोचन्ति पण्डिताः न त्वेवाहम् जातुनासम् <Nadship> नेवाहम् जातुनासम् न त्वम् नेमे जनाधिपःमे जनाधिपः <Nadship> न चैव न भविष्यामः <Nadship> न <ना> चैव न भविष्यामः <Nadship> सर्वे वयमतः परम् <दाप्रं, Nadship> सर्वे वयमतः परम् तेहिनोऽस्मिन् यथा देहे देहेऽस्मिन् यथा देहे

स्तितिक्षस्व भारत आस्ति तिक्षस्व भारत यं हि न व्यथयन्ते ते यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभो पुरुषं पुरुषर्षभ समदुःख सुखम् धीरम् सम दुःख सुखम् सोऽमृतत्वाय कल्पतेऽमृतत्वाय कल्पते नासतो विद्यते भावो नासतो विद्यते भावो नाभावो विद्यते सतः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस् उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तद्विद्धि अविनाशितु तद्विद्धि येन सर्वमिदं ततम् येन सर्वमिदं ततम् विनाशमव्ययस्यास्य विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः नित्यस्योक्ताः शरीरिणः अनाशिनो अनाशीनोऽप्रमेयस्य तस्मात् युध्यस्व भारत तस्माद् युद्धस्व भारत य वेत्ति यश्चैनं मन्यते हतम् यश्चैनं मन्यते हतम् तौ न विजानीतो न विजानीतो नायं हन्ति न हन्यते नायम् हन्ति न हन्यते न जायते म्रियते वा कदाचिन् न जायते म्रियते वा कदाचिन् नायम् भूत्वा भवितावान् भूयः नायम्भूत्वा भवितावान् भूय अजो नित्यः शाश्वतोऽयम् पुराणो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे वेदाविनाशिनम् नित्यम् वेदाविनाशिनम् नित्यम् मजमव्ययम कथम स पुरष पाथ कथम सुर कंघातति हम घात वि जीर्णा यहायसी जीर्ण नवा गृति नरोपरा गृति नरोपरा तथा शरीराणि विहाय जीर्णा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि नन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं दहति पावकः न चैनं क्लेदयन्त्यापो चैनं क्लेदयन्त्यापो न शोषयति मारुतः न शोषयति मारुतः अच्छेद द्योऽयमदाह्योऽयम् अचिद्योयमदाह्योऽयम् अक्लेद्यो शोष्य एव च क्लेद्योष्य एव च नित्यः सर्वगतः स्थाणुर्नित्यः सर्वगतः स्थाणुर् अचलोऽयं सनातनः अचलोऽयं सनातन अव्यक्तोऽयमचिन्त्योऽयम् अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनम् तस्मादेवं विदित्वैनम् नानुशोचितुमर्हसि नानुशोचितुमर्हसि अथ चैनम् नित्यजातम् नित्यजातम् नित्यं वा मन्यसेऽमृतम् नित्यम् वा मन्यसेऽमृतम् तथापि त्वम् महाबाहो तथापि त्वम् महाबाहो नैवं शोचितुमर्हसि नैवं शोचितुमर्हसि जात जातस्य मृत्यु ध्रो मृत्यु ध्रुवम् जन्म च ध्रुवम् जन्म नत्वं च तस्माद् परिहार्येऽर्थे न शोचितुमर्हसि न शोचितुमर्हसि अव्यक्तादीनि भूतानि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्रकापरिदेवना तत्रकापरिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वा पेनं वेदन चैव कश्चित् श्रुत्वा पेनं वेदन चैव कश्चित् देहि नित्यमवध्योयम् देही नित्यमवध्योऽयम् देहे सर्वस्य भाव

क्षत्रियस्य न विद्यते क्षत्रियस्य विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् स्वर्गद्वारमपावृतम् क्षत्रियाः पार्थ क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् लभन्ते चेत्व अथ चेत्त्वमिमं धर्म्यम् अथ चेत्मं धर्म्यम् सङ्ग्रामं न करिष्यसि न करिष्यसि ततः स्वधर्मं कीर्तिं च च हित्वा पाप मवाप्स्यसि त्वाप्स्यसि अकीर्तिं चापि भूतानि कीर्तिं चापि भूतानि कथै इष्यन्ति ते व्ययाम संभावितस्य च कीर्तिर् मरणाद

प्राप्स्यसि स्वर्गम् वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्षसेमहिम् जित्वा वा भोक्षसेमहिम् तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा सुख दुःखे समे कृत्वा लाभा लाभ जया जय लालाभो जया जय तुधा युजस्व तुधा युज्यव नई पाप मसीं पाप मसी तेहता सांख्ये तेहताे बुद्धि शृणु बुद्धि शृणु बुद्ध्याुक्त यथ बुद्ध्याुक्त मया पार्थ कर्म बंधम प्रहास

एकेह कुरुनन्दन एकेह कुरुनन्दन बहुशाखा ह्यनन्ताश्च बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनाम् बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचम् यामिमां पुष्पितां वाचम् प्रवदन्त्य विपश्चितः प्रवदन्त्य विपश्चितः वेदवादरतः पार्थ वेदवादरतः पार्थ नान्यदस्तीति वादिनः नान्य वादिनः कामात्मानः स्वर्ग परा कामात्मानः स्वर्गपरा परा जन्म कर्म फलप्रदाम् जन्म कर्म फलप्रदाम् क्रियाविशेष बहुलाम् क्रियाविशेष बहुलाम् भोगैश्वर्यगतिं प्रति भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानाम् ओगैश्वर्यसक्तानाम् तयापहृतचेतसाम् व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः समाधौ न विधीयते समाधौ नैगुण्यविषया वेदा त्रिगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुनो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यानर्थ उद पानी यानर्थ उद पानी सर्वतः सर्वतःलुतोदके तावान् सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा कर्मफलहेतुर्भुर् माते सङ्गोस्त्वकर्मणि माते सङ्गोस्त्वकर्मणि योगस्थः कुरु कर्माणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जयो सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा सिद्धसिद्ध्योः समो भूत्वा समत्वम योग उच्चते समत्वम योग उच्चते दूरे नैहवरम कर्मो दूरे नैहवरम कर्म बुद्धि योगा धनंजय बुद्धि योगा धनंजय बुद्धौ शरणम अनविच्छ बुद्धौ शरणम अनविच्छ कृपणाः फल हेतव कृपणाः फल हेतव बुद्धि युक्तो कृतदुष्कृते सुकृतदुष्कृते तस्माद्योगाय युज्यस्व तस्माद् युज्यस्व योगः कर्मसु कौशलम् योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि कर्मजं बुद्धियुक्ता हि फलम् त्यक्त्वा मनीषिणः फलम् त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्तः जन्मबन्धः विनिर्मुक्तः पदम् गच्छन्त्यनामयम् पदम् गच्छन्त्यनामयम् यदा ते मोहकलिलम् तदा ते बुद्धिर्व्यतितरिष्यति बुद्धिर्व्यतितरिष्यति तदागन्तासि निर्वेदम् तदागन्तासि श्रोतव्यस्य श्रुतस्य च श्रोतव्यस्य श्रुतस्य च यदा स्थाति निश्चला सधावचला बुद्धि तदा योगम वापसी अर्जुन उवाच स्थित प्रज्ञा केशव स्थित किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवान् उवाच श्री प्रजहाति यदा कामान् कामान। सर्वान् पार्थ मनोगतान् सर्वान् पार्थ मनोगतान् आत्मनेवात्मना तुष्टः आत्मनेवात्मा तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनः

तत्तत्प्राप्य शुभाशुभम् तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् चायम् कूर्मोऽङ्गानीव सर्वशः कूर्मोऽङ्गानीव सर्वश इन्द्रियाणि इन्द्रियाणीन्द्रियार्थेभ्यश्च तस्य प्रज्ञा प्रतिष्ठिता प्रतिष्ठिता विषया निवर्तन्ते निराहारस्य देहिनः निराहारस्य देहिन रसवर्जम् रसोऽप्यस्य परम् दृष्ट्वा निवर्तते परम् दृष्ट्वा निर्तते यततो ह्यपि कौन्तेयपि कौन्तेय पुरुषस्य विपष्टितः इन्द्रियाणि प्रमाथीनि इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य तानि सर्वाणि संयम्य युक्त आसीत् मत्परः युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः सङ्गात् सञ्जायते काम कामत क्रोधो भी कामत क्रोधो भी जायते भवति सम्मोह क्रोधात भवति सम्मोह सम्मोहात् स्मृति विभ्रम सम्मोहात् स्मृति विभ्रम स्मृति भ्रंशात् बुद्धिनाशो स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रनश्यति राग द्वेषवियुक्तैस्तु रागद्वेष वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा आत्म प्रसादमधिगच्छति प्रसादमधिगच्छति प्रसादे सर्वदुःखानाम् प्रसादे सर्वदुःखानाम् हानिरस्योपजायते हानिरस्योपजायते प्रसन्नचेतसो ह्यासु प्रसन्नचेतसो ह्याशु, प्रसन्न ह्याशु। बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य नास्ति न चायुक्तस्य भावना भावना न चाभाव यतः शान्तिर्नशान्तिर् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरताम् यन्मनोनुविधीयते

तस्यां जागरति संयमी तस्यां जागरति संयमी यस्याम् जागृतिभूतानि तस्याम् जागृतिभूतानि सा निशा पश्यतो मुनेः आ निशा पश्यतो मुने आपूर्यमाण मचल समुद्रमापः प्रविशन्ति यद्वत् समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायम् प्रविशन्ति सर्वे यद्वत् कामायम् प्रविशन्ति सर्वे सशान्तिमाप्नोति न कामकामी शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् विहाय कामान् कामान्यः सर्वान् पुमांश्च चरति निःस्पृहश्चरति निःस्पृहः निर्ममो निरहङ्कारः निरहङ्कारः सशान्ति अधिगच्छति शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ एषा ब्राह्मी स्थितिः पार्थ नयनाम् प्राप्त प्राप्य विमुह्यति स्थिवामकाले ब्रह्म निर्वाण मृक्षति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाम योग श्री कृष्णार्जुन संवादे श्री साङ्ख्ययोगो नाम साङ्ख्ययोगो नाम द्वितीयोऽध्यायः